शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिविरध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् वासुदेवाय ओम शीर्षा पुरुष सहस्राक्ष सहस्रपाद स भूमिं विश्वतो ऋत्वात्यतिष्ठद्दशाङ्गुल ओम पुरुषाय वेदं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वशेषानो यदन्नेनातिरोहति तावान् समहिमातो जायांश पुरुषः स्वाभूतानि त्रिपादस्यामृतं दिवि ओम त्रिपादोर्ध्वोदयेत् पुरुषः पादोऽस्य यः भवत् पुनः ततो विश्वं व्यक्रामत्शासनानशने अभि ओम भूर्भुवस्वः समर्पयामि ओम तस्माद् विराजो विराजो अधिपुरुषः स जातो अत्यर्च पश्चात् भूमिमथो पुरः ओम यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाजं ग्रीष्मयुग्मशरद्धभिः यं समर्पयामि स्वसमेत विश्वतः सोमवृष्ण्या भवावाजस्य संगथे समुद्भूतं देवर्षे पितृदुत्कृतं पयो ददामि देवेश स्नानार्थं प्रतिगृह्यताम् स्नानं समर्पयामि स्नानान्तरेण शुद्धोदक स्नानं समर्पयामि गुणोकार संजष्णोरश्वस्य वाजनाः सुरभिनो